ഭഗവേ വസുദേശക അൻപത്തി ഒൻപത് വേണുഗാന വർണ്ണനം തപൂർണവളായ കോമളം പ്രേമദോഹനം അശേഷമോഹനം ബ്രഹ്മതചിന്മുദാത്മകം വീക്ഷ सम्मुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमात् तद्विलोकनरदास्तदस्तदा गोपिकास्तवनसेहि हरे काननूपगदिमप्यहर्मुखे निर्गते भवति दत्तदृष्ट्या त्वद्गतेन मनसा मृगेक्षणा वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिकानान्दमितवान् भवानपि स्निग्धपादपदले मनोरमे विद्यया कलितपादमास्तिदः प्रत्यपूरयद वेणुनालिकां मारबाणधुदकेचरीकुलं निर्विकारपशुपक्षिमण्डलं द्रावणं च तावकं व्यजनि मेणुकूजितम् मेणुरीन्द्रतरलाङ्गुलीतलं तालसञ्चलितपादपल्लवं तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विशङ्गभवदङ्गदर्शिनीः केचरी खगमृगान् पशूनपि तत्पदप्रणयि काननं च ताः धन्यधन्यमिति नन्नमानयन् हापि पेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतोपद कृतं त्यागुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्थमङ्गना चित्तयोनिजनितादनुग्रहात् बद्धरागविवशस्तुयि प्रभो नित्यमा पुरिह कृत्यमूढताम् हि देहिस्वभावात् मोक्षोपायो यज्ञदस्यानवा स्यात् तासां तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहे मां सर्वत्र गोविन्दनाम सङ्गीर्तनं गोविन्दः गोविन्दः